प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये विरजवक्त्राद्याः आदिशज्या परशतं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये तनप्तारं क्षेत्रे पौत्रमकल्मषम् पराशरात्मजं वन्दे स्वतातं तपोनिधिं व्यासाय विष्णुरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः शुद्धाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे वैशम्पायन उवाच धर्मानशेषेण किमेकं दैवतं लोके को धर्म सर्वधर्माणां भवतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात् उवाच प्रभं देवदेवमनन्तं पुरुषोत्तमं सुबन्धाम सहस्रेण पुरुषस्तुतः तमेव चार्चये नित्यं भक्त्या पुरुषमव्ययम् यजमानस्तमेव च सर्वलोकमहेश्वरम् लोकाध्यक्षं स्वभद्यत्यं दिवो भवेत् लोकानां कीर्तिवर्धनम् महद्भूतं तपवोद्भवम् मे सर्वधर्माणां महत् पुण्डरीकाक्षं सवैरच्चेन्नरः सदा परमं यो महद्ब्रह्म पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां यतः सर्वाणि भूतानि व्याधिमागमे यान्ति पुनरेकयुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि कानि गौराणि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये तथा देवो भगवान् देवकीसुतः नन्दनः साम्यक्ते विनियुज्यते प्रभविष्टं महेश्वरं नमामि पुरुषोत्तमम् स्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप् श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता भानुरिति बीजम् उद्भवाक्षोभणो देव इति परमो मन्त्रः चक्रीति केरकम् शाङ्गधर्मागदाधरयेद्रस्तम् रथाङ्गपाणिरक्षोभ्येति नेत्रम् श्यामगस्वामेति कवचम् आनन्दं परब्रह्मेति योनिः सुदर्शनकाल इति दिग्बन्धः विश्वरूप इति ध्यानम् जपे विनियोगः